द्वादश स्कन्धः अथ चतुर्थोऽध्यायः, 4th chapter from श्लोका 1. श्रीशुक उवाच कालस्ते परमान्वादिः द्विपरार्धावधृन्नृप कालस्ते परमान्वादिः द्विपरार्धावधृन्नृप कथितो युगमानं च शृणु कल्पलयौ अपि चतुर्युग सहस्रं च ब्रह्मणो दिनमुच्यते चतुर्युग सहस्रं च ब्रह्मणो दिनमुच्यते चतुर्युग सहस्रं च ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवः चतुर्दश विशाम्पते सकल्पो यत्र मनवः चतुर्दश विशाम्पते सकल्पो यत्र मनवः चतुर्दश विशाम्पते चतुर्युग सहस्रं च ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवः चतुर्दश विशाम्पते तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता इमे तत्र कल्पन्ते प्रलयाय हि तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि। एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् शेतेऽनन्तासनो विश्वम् आत्मसात्कृत्य चात्मभूः एते नन्दासनो विश्वम् आत्मसात्कृत्य चात्मभूः एते नन्दासनो विश्वम् आत्मसात्कृत्य चात्मभूः एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वसृक् एतेनन्तासनो विश्वम् आत्मसात्कृत्य चात्मभूः द्विपरार्धे त्वतिक्रान्ते ब्रह्मणः परमेष्टिनः तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै तदा
एषः प्राकृतिको राजन् प्रलयो यत्र लीयते एष प्राकृतिको राजन् प्रलयो यत्र लीयते एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु सङ्घातो विघात उपसादिते आण्डकोशस्तु सङ्घातो विघात उपसादिते आण्डकोशस्तु सङ्घातो विघात उपसादिते एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु सङ्घातो विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति शतवर्षाणि भूमौ राजन्न वर्षति शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्नेहि अन्योन्यं भक्षमाणाः क्षुधार्दिताः अन्योन्यं भक्षमाणाः तदा निरन्नेहि भक्षमाणाः क्षुधार्दिताः शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्नेहि भक्षमाणाः क्षुधार्दिताः क्षयं यास्यन्ति शनकैः कालेन उपद्रुताः प्रजाः क्षयं यास्यन्ति शनकैः कालेनोपद्रुता प्रजाः क्षयं यास्यन्ति शनकैः कालेनोपद्रुता प्रजाः क्षयं यास्यन्ति शनकैः कालेन उपद्रुता प्रजाः क्षयं यास्यन्ति शनकैः कालेन उपद्रुता प्रजाः क्षयं यास्यन्ति शनकैः कालेन उपद्रुता प्रजाः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः क्षयं यास्यन्ति शनकैः कालेन उपद्रुता प्रजाः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः रश्मिभिः पिबते घोरैः सर्वं नैव विमुञ्चति ततः संवर्तको वह्निः सङ्कर्षणमुखोत्थितः तत्यनिलवेगोत्तः शून्यान् भुवि वरानथ तदत्यनिलवेगोत्त शून्यान् भुवि वरानत तदत्यनिलवेगोत्त शून्यान् भुवि वरानत उपर्यदः समन्ताच्च शिखाभिः वह्निसूर्ययोः उपर्यदः समन्ताच्च विकाभिर्वह्निसूर्ययोः उपर्यदः समन्ताच्च विकाभिर्वह्निसूर्ययोः जगत्यनिलवेगोत्त शून्यान् भुवि वरानत उपर्यदः समन्ताच्च विकाभिर्वह्निसूर्ययोः दह्यमानं विभात्यण्डं दग्धगोमयपिण्डवत्
ततः प्रचण्ड पवनो वर्षाणाम् अधिकं शतम् परः सांवर्तको वाति धूम्रं खं रजसावृतम् परसांवर्तको वादी धूम्रं खं रजसावृतम् परसांवर्तको वादी धूम्रं खं रजसावृतम् ततो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः तदो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः तदो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः परसांवर्तको वादी धूम्रं खं रजसावृतम् तदो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः शतं वर्षाणि वर्षन्ति तदन्तिरभसस्वनैः तत एकोदकं विश्वं ब्रह्माण्ड विवरान्तरम् तदा भूमेर्गन्धगुणं ग्रसत्याप उदप्लवे तदा भूमेर्गन्धयुगं ग्रसन्त्याप उदप्लवे तदा भूमेर्गन्धयुगं ग्रसन्त्याप उदप्लवे तदा भूमेर्गन्धगुणं ग्रसन्त्याप्य उदप्लवे तदा भूमेर्गन्धगुणं ग्रसन्त्याप उदप्लवे तदा भूमेर्गन्धगुणं ग्रसन्त्याप उदप्लवे ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते तदा भूमेर्गन्धगुणौ ग्रसन्त्याप उदप्लवे ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते अपाम्रसमथो तेजः तालीयन्ते तनीरसाः ग्रसते तेजसोरूपं वायुस्तद्रहितं तदा लीयते चानिले तेजः वायोखं ग्रसते गुणम् लीयते चानिले तेजो वायोखं ग्रसते गुणौ लीयते चानिले तेजः वायोखं ग्रसते गुणम् स वै विशति खं राजन् ततश्च नभसो गुणम् स वै विशदिकं राजन् तदश्च नभसो गुणौ स वै विशदिकं राजः तदश्च नभसो गुणौ स वै विशति खं राजन्
ततश्च नभसो गुणम् स वै विशदिकं राजन् तदश्च नभसो गुणम् स वै विशदिकं राजन् तदश्च नभसो गुणम् दीयते चानिले तेजः वायो तुं द्रसते गुणौ स वै विशदिकं राजन् तदश्च नभसो गुणम् शब्दं ग्रसति भूतादिः नभस्तम् अनुलीयते शब्दं भूतादिः नभसमनुलीयते शब्दं ग्रसति भूतादिः नभस्तमनुलीयते तैजसश्चेन्द्रियाण्यङ्गदेवान् वैकारिको गुणैः वैकारिको गुणैः शब्दं ग्रसति भूतादिः नभस्तमनुलीयते तेजसश्चेन्द्रियाण्यङ्गदेवान् वैकारिको गुणैः महान् ग्रसत्यहङ्कारम् महान् ग्रसति अहङ्कारम् गुणाः सत्त्वादयश्च तम् महान् ग्रसति अहङ्कारं गुणाः सत्त्वादयश्च तम् महान् ग्रसति अहङ्कारं गुणाः सत्त्वादयश्च तम् ग्रसते व्याकृतम् राजन् गुणान् कालेन चोदितम् ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितौ ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितौ महान् ग्रसति अहङ्कारं गुणाः सत्त्वादयश्च तम् ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितौ न तस्य कालावयवैः परिणामादयो गुणाः अनादि अनन्तमव्यक्तम् नित्यं कारणम् अव्ययम् न यत्र वाचो न मनो न सत्त्वम् न यत्र वाचो न मनो न सत्त्वं न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महदादयोमि तमो रजो वा महदादयोमि तमो रजो वा महदादयोमि न प्राणबुद्धीन्द्रियदेवता वा न प्राणबुद्धीन्द्रियदेवता वा न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न सन्निवेशः खलु लोककल्पः न सन्निवेशः खलु लोककल्पः न तत्र वाचो न मनो न सत्त्वं तमो रजो वा मगधातयोमि न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न स्वप्नजागृह्ण च तत्सु सुषुप्तम् नखं जलं भूरनिलोग्निरर्कः संसुप्तवच्छून्यवदप्रतर्क्यम् तन्मूलभूतं पदमामनन्ति
लयः प्राकृतिको ह्येष पुरुषाव्यययोर्यथा लयप्राकृतिकोऽप्येष पुरुषाव्यक्तयोर्यथा लयप्राकृतिकोऽप्येष पुरुषाव्यक्तयोर्यथा शक्तयः सम्प्रलीयन्ते विवशाः कालविद्रुताः भक्तयः सम्प्रलीयन्ते विवशात् कालविद्रुताः सक्तयः सम्प्रलीयन्ते विवशात् कालविद्रुताः लयप्राकृतिकोऽप्येष पुरुषाव्यक्तयोर्यथा सक्तयः सम्प्रलीयन्ते विवशात् कालविद्रुताः बुद्धीन्द्रियार्थरूपाणि ज्ञानं भाति तदाश्रयम् बुद्धीन्द्रियार्थरूपाणि ज्ञानं भाति तदाश्रयम् बुद्धीन्द्रियार्थरूपाणि ज्ञानं भाति तदाश्रयम् दृश्यत्वाव्यक्तिरेकाभ्याम् आद्यन्तवदवस्तु ययत् बुद्धीन्द्रियार्थरूपाणि ज्ञानं भाति तदाश्रयम् दीपश्चक्षुश्च रूपं च ज्योतिषो न पृथक् भवेत् दीपचक्षुश्च रूपं च ज्योतिषो न पृथक् भवेत् दीपचक्षुश्च रूपं च ज्योतिषो न पृथक् भवेत् एवं कानि मात्राश्च न स्युरन्यतमादृतात् एवं कानि मात्रा च न स्युः अन्यतमादृतात् न स्युः अन्यतमादृतात् न स्युः अन्यतमादृतात् एवं कानि मात्रा च न स्युरन्यतमादृतात् दीपचक्षुश्च रूपं च ज्योतिषो न पृथक् भवेत् एवं कानि मात्रा च न स्युरन्यतमादृतात् बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति च उच्यते मायामात्रमिदं राजन्नानात्वं प्रत्यगात्मनि प्रत्यगात्मनि श्री अरगे नमः। श्री हरे नमः।